इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः इष्टान् भोगान् हि वो देवाः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः यो भुङ्क्तेस्तेन एव सः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो ಭುಂಕ್ತೇಸ್तेन एव ಸಹ. ಶ್ಲೋಕಾರ್ಥ. ಯಜ್ಞದಿಂದ ಸಂತೃಪ್ತರಾದ ದೇವತೆಗಳು ನಿಮಗೆ ಇಷ್ಟವಾದ ಭೋಗಗಳನ್ನು ನೀಡುತ್ತಾರೆ. ಅವರಿಂದ ಪಡೆದ ವಸ್ತುಗಳನ್ನು ದೇವತೆಗಳಿಗೆ ಸಮರ್ಪಿಸದೆ ಯಾವನು ತಾನೇ ಭೋಗಿಸುತ್ತಾನೆಯೋ ಅವನು ಕಳ್ಳನೇ ಸರಿ.